ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। नारायणं पद्मभुवं वसिष्ठं शक्तिं च तत्पुत्रपराशरं च व्यासं शुकं गौडपदं महान्तं गोविन्दयोगीन्द्रमथास्य शिष्यम् श्रीशङ्कराचार्यमथास्य पद्मपादं च हस्तामलकं च शिष्यं तं तोटकं वार्तिककारमन्यानस्मद्गुरून् सन्ततमानतोऽस्मि। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करम्। अपारकरुणा सिन्धुं ज्ञानदं शान्तरूपिणम् श्रीचन्द्रशेखरगुरुं प्रणमामि मुदान्वहम्। यत्कृपालेशमात्रेण पुमान् पूर्णः प्रजायते तं वन्दे ब्रह्मविद्धुर्यं सद्गुरुं चन्द्रशेखरम्। साक्षात्कृतं दयानन्दं परमार्थस्वरूपिणम् तत्त्वज्ञानप्रशास्तारं प्रणतोऽस्मि परं पदम्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। मौनो व्याख्या प्रकटितपरब्रह्मतत्त्वं युवानम् वर्चिष्ठान्ते वसदृशिगणैरावृतं ब्रह्मनिष्ठैः आचार्येन्द्रं करकलितचिन्मुद्रमानन्दरूपम् स्वात्मा रामं मुदितवदनं दक्षिणामूर्तिमीडे। मौनं व्याख्या प्रकटित परब्रह्म तत्त्वं परब्रह्मतत्त्वं युवानं युवानं वसिष्ठान्ते वसिष्ठान्ते वसदृशिगणैः वसदृशिगणैरावृतं आवृतं ब्रह्मनिष्ठैः ब्रह्मनिष्ठैः आचार्यं आचार्येन्द्रं आचार्येन्द्रं करकलितचिन्तमुद्रामानन्दरूपम् करकलितचिन्मुद्रामानन्दरूपम् स्वात्मा स्वात्मा रामं रामं मुदितवदनं मुदितवदनं दक्षिणामूर्तिमीडे दक्षिणामूर्तिमीडे। वटविटपि समीपे भूमिभागे निषण्णम्
सकलमुनिजनानां ज्ञानदातारमारात् त्रिभुवनगुरुमीशं दक्षिणामूर्तिदेवम् जननमरणदुःखच्छेददक्षन्नमामि पटविटपि समीपे भूमिभागे शन्नम् सकलमुनिजनानां ज्ञानधारामरात् त्रिभुवनगुरुमीशं दक्षिणामूर्तिदेवम् जननमरणदुःखच्छेददक्षं नमामि। चित्रं भट्टतरोर्मूले वृद्धा शिष्या गुरुर्युवा गुरोस्तु मौनं व्याख्यानं शिष्यास्तु छिन्न संशया चित्रं वटतरोन्मूले वृद्धा शिष्या गुरुर्युवा गुरोस्तु मौनं व्याख्यानं शिष्यास्तु छिन्न संशयाः। निधये सर्वविद्यानां विषये भवरोगिणां गुरवे सर्वलोकानां दक्षिणामूर्तये नमः। निधये सर्वविद्यानां विषये भवरोगिणां गुरवे सर्वलोकानां दक्षिणामूर्तये नमः। ॐ नमः प्रणवार्थाय शुद्धज्ञानैकमूर्तये निर्मलाय प्रशान्ताय दक्षिणामूर्तये नमः। ॐ नमः प्रणवार्थाय शुद्धज्ञानैकमूर्तये निर्मलाय प्रशान्ताय दक्षिणामूर्तये नमः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। विश्वं दर्पणदृश्यमाननगरी तुल्यं निजान्तर्गतम् पश्यन्नात्तनिमायया भगिरिवोद्धूतं यथा निद्रया यः साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयम् तस्मै श्रीगुरुमूर्तये नमः। इदं श्रीदक्षिणामूर्तये। विश्वं दर्पणदृश्यमाननगरी तुल्यं निजान्तर्गतं पश्यन्नात्मनिमायया बहिर्भूतं यथा निद्रया यः साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्भयम् तस्मै श्रीगुरुमूर्तये नमः। इदं श्रीदक्षिणामूर्तये। इदं दृश्यमानं जगत् दर्पणदृश्यमाननगरी तुल्यं भवति इत्युक्ते मिथ्या। मिथ्या स्वतः न सिद्ध्यति, अतः निजान्तर्गतम्। किन्तु इदं जगत् मायया बहिः उद्भूतम् इव दृश्यते यथा निद्रया।
यः ज्ञानकाले प्रबोधसमये स्वात्मानम् अद्वयं स्वात्मानं साक्षात् कुरुते सः एव गुरुः सः एव गुरुः सः दक्षिणामूर्तिः एव तस्मै गुरवे गुरुमूर्तये नमः मम नमस्कारः अहं नमस्करोमि इति श्लोकस्य अर्थः इदानीं तत्त्वसुधाति टीकायाम् अस्माभिः दृष्टं पूर्वं गतवर्गे एतत्पर्यन्तं मूर्तिविग्रहो यस्य तस्मै इति अस्यां पङ्क्तौ टीकाकारेण उक्तं यत् गुरुः त्रिविधपरिच्छेदशून्यः परिच्छेदशून्यः गुरुः साक्षात्कृत ब्रह्म तत्वतया त्रिविधपरिच्छेदशून्यः लोके दृश्यते पदार्थाः ते त्रिभिः परिच्छेदैः वर्तन्ते देशतः कालतः वस्तुतः देशेन देशकाल वस्तु परिच्छेदः पदार्थाः लोके वर्तन्ते गुरुः अपरिच्छेदः इत्युक्ते देशतः कालतः वस्तुतः न भिन्नः इति भेदः इत्युक्ते तैः देशकालवस्तुभिः परिच्छेदः न वर्तते परिच्छेदः न वर्तते इत्युक्ते भेदरहितः तो भिन्नः भेदैः रहितः इत्युक्ते व्यापकः लोके दृश्यमानाः पदार्थाः बहवः पदार्थाः दृश्यन्ते तेभ्यः भिन्नः तदेव भिन्नः तदर्थमेव भिन्नः इति उक्तं परिच्छेदरहितः इत्युक्ते परिच्छेदशून्यः इत्युक्ते परिच्छेदरहितः भेदैः रहितः इत्युक्ते गुरुः नित्यः यदि किमपि वस्तु देशतः वा कालतः वस्तुतः वा परिच्छेदः भवति तर्हि अनित्यः भवति परिच्छिन्नत्वात् अनित्यः आत्मा नित्यः इत्युक्ते भेदरहितः एतैः भेदैः रहितः देशतः वा कालतः वा वस्तुतः वा परिच्छेदः नास्ति आत्मा एकः भिन्न आत्मा अन्य आत्मा नास्ति एकः एव आत्मा अन्य वस्तु नास्ति आत्मनः अन्य वस्तु वक्तुं न शक्यते आत्मा अधुना अस्ति पूर्वं न आसीत् भविष्यति न भविष्यति इति न वक्तुं शक्यते सदा वर्तते अनित्यः न जायते न म्रियते तद्वत् देशतः अत्र अस्ति तत्र नास्ति इत्यपि वक्तुं न शक्यते सर्वत्र सर्वव्यापी तद्वत् इत्युक्ते त्रिविधपरिच्छेदशून्यः इत्युक्ते आत्मा एव त्रिविधपरिच्छेदशून्यः ब्रह्म एव सः एव गुरुः यः आत्म साक्षात्कारं कुरुते ब्रह्मतत्त्वतया आत्मसाक्षात्कारं कुरुते सः एव गुरुः पूर्वम् अज्ञानी इदानीं ज्ञानी सः गुरुः
अतः सः ज्ञानप्राप्त्यनन्तरं ज्ञानोपदेष्टा पुरुषः भवति। अतः तस्मै तन्गुरुमूर्तये दक्षिणामूर्तये दक्षिण दिक् अभिमुखा मूर्तिः विग्रह सः तस्मै मम नमस्कारः। सः साक्षात् ब्रह्मस्वरूपः अस्ति। सः पुरुषः, पूर्णत्वात् पुरुषः परमात्मा। सः ज्ञानदाता, सः एव गुरुः। श्री गुरुः, श्रिया युक्तः गुरुः। श्री इति युक्ते श्री तत्त्वबोधात्मिका शोभा श्रीः। श्रीः अस्य अस्ति इति श्रीमान् इति लोके वदति। श्रीः श्री अस्य अस्ति। यथा धनम् अस्य अस्ति इति धनवान्, तद्वत् श्रीमान्। श्रीः इत्युक्ते तत्त्वबोधात्मिका शोभा श्रीः। अतः श्री गुरुमूर्तये नमः इति तद्रूपेण सः अवस्थितः। गुरुरूपेण गुरुस्वरूपेण भासमानाय दक्षिणामूर्तये परमात्मने नमः इति। अद्य अस्मात् पङ्क्तेः आरभ्य पठामः। परमाद्वैतविज्ञानं कृपया वै ददाति यः सोऽयं गुरुर्गुरुः साक्षात् शिव एव न संशयः। भवानपि रटतु। परमाद्वैतविज्ञानं कृपया वै ददाति यः परमाद्वैतविज्ञानं कृपया वै ददाति यः सोऽयं गुरुर्गुरुः साक्षात् शिव एव न संशयः। सोऽयं गुरुर्गुरुः साक्षात् शिव एव न न संशयः इत्यादि वचनशतेभ्यः वचनशतेभ्यः ज्ञानोपदेष्टा ज्ञानोपदेष्टा गुरुः गुरुः साक्षात् परमेश्वरः एव साक्षात् परमेश्वरः एव अथवा श्रीमती सच्चिदानन्दात्मिका गुरुभिः सच्चिदानन्दात्मिका गुरुर्भिः अतिमहत्तरा मूर्तिः अतिमहत्तरा मूर्तिः स्वरूपं यस्य सः स्वरूपं यस्य सः तथा तस्मै श्री गुरुमूर्तये श्रिया अनाद्यचिन्त्यमाया शक्त्या दक्षिणः सृष्टिस्थित्यन्त विरचनानि निपुनश्च असौ परमार्थतः विरचनानि परमार्थतो सृष्टिस्थित्यन्त विरचनानि निपुणः निपुणश्वासौ सृष्टिस्थित्यन्त विरचना निपुणः
सृष्टिस्थित्यन्त विरचनानि विरचनानि पुनः च च च असौ परमार्थतः अमूर्तिश्च असौ परमार्थ परमार्थतो मूर्तिश्च उद्दिश्य मूर्तिः च अमूर्तिः च अमूर्तिश्च अमूर्तिश्च आकार विशेषरहितः आकारविशेषरहितः अस्तूलमननु इत्यादि श्रुतेः अस्तूलमननु इत्यादि श्रुतेः सह दक्षिणामूर्तिः सह सः दक्षिणामूर्तिः दक्षिणामूर्तिः तस्मा इदं नमः तस्मादिदं नमः पृथ्वीभावः अस्तु इति शेषः पृथ्वीभावः अस्तु इति शेषः पृथ्वीभावश्च पृथ्वीभावश्च स्वात्मनः परमेश्वरे स्वात्मनः परमेश्वरे परमेश्वरे एकत्वेन समर्पणम् एकत्वेन समर्पणम् अत्र च अत्र च पूर्वार्धेन पूर्वार्धेन त्वं पदार्थ उक्तः त्वं पदार्थोक्तः उत्तरार्धे उत्तरार्धे श्रीगुरुमूर्तये श्रीदक्षिणामूर्तये इति श्रीगुरुमूर्तये दक्षिणामूर्तये इति पदद्वयेन पदद्वयेन मूर्तिद्वययुक्तः मूर्तिद्वययुक्तः तत्पदार्थः तत्पदार्थः उक्तः उक्तः स्वात्मानम् अद्वयम् इति स्वात्मानम् अद्वयम् इति पदद्वयसामानाधिकरण्येन पदद्वय सामानाधिकरणेन करणेन यत्तच्छब्दाभ्यां च यत्तच्छब्दाभ्यां च प्रत्यग्ब्रह्मैक्यलक्षणः प्रत्यग्ब्रह्मैकलक्षणः वाक्यार्थः उक्तः वाक्यार्थः उक्तः सकलवेदान्तप्रसिद्धः सकलवेदान्तप्रसिद्धः अयम् एव अर्थः अयम् एव अर्थः उत्तरश्लोकैः उत्तरश्लोकैः प्रपञ्च्यते प्रपञ्च्यते दर्पणदृश्यमाननगरी तुल्यम् दर्पणदृश्यमाननगरीतुल्यम् निजान्तर्गतं विश्वम् निजान्तर्गतं विश्वम् यथा निद्रया यथा निद्रया तथा आत्मनि मायया तथा आत्ममायया बहिः उद्भूतम् इव बहिः उद्भूतम् इव पश्यन् पश्यन् यः प्रबोधसमये यः प्रबोधसमये अद्वयं स्वात्मानम् एव अद्वयं स्वात्मानम् एव साक्षात्कुरुते साक्षात् कुरुते तस्मै इदं नमः तस्मै इदं नमः इति अन्वयः इति अन्वयः श्लोकस्य अन्वयः एवम् एव एवम् एव अस्य अर्थः अस्यार्थः वार्तिकाकारेण संगृह्य उक्तः वार्तिककारेण संगृह्य उक्तः ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने
ईश्वरोऽनुरात्मेति मूर्तिभेदविभागिने व्योमपद्व्याप्तदेहाय दक्षिणामूर्तये नमः। व्याप्तदेहाय दक्षिणामूर्तये नमः इति इति प्रथमश्लोकस्य टीका समाप्ता। परमाद्वैतविज्ञानं कृपया वै ददाति यः स्वयं गुरुः साक्षात् शिवः न एव संशयः। अत्र गुरुः साक्षात् शिवः इति गुरुपरमेश्वरयोः अभेदः प्रतिपादितः अस्ति। यः गुरुः सः परमेश्वरः, तयोः भेदः नास्ति। गुरुदेवः, गुरुः एव देवः, गुरुर्ब्रह्मा गुरुर्विष्णुः, गुरुर्देवो महेश्वरः। अतः गुरुः एव महेश्वरः, अत्र न संशयः। गुरुः परमाद्वैतविज्ञानस्य प्रदाता। परम अद्वैत अतो परमाद्वैत, परम अद्वैत, परम अद्वैत विज्ञानं तस्य प्रदाता गुरुः। तदेव गुरुः गृह्णाति उपदिशति इति गुरुः। आत्मतत्त्वं ब्रह्मतत्त्वम् उपदिशति गुरुः। सः दाता, उपदेष्टा, उपदेशं ददाति, अतः दाता। लोके विद्यायाः दातारः दृश्यन्ते। बह्वयः विद्यायाः सन्ति। अपरा विद्यायाः दातारः दृश्यन्ते, बहवः सन्ति। किन्तु यः परम अद्वैत विज्ञानं ददाति सः एव यथार्थ गुरुः। अन्ये अपि गुरवः, किन्तु यथार्थ गुरुः कः इति पृच्छेत्। यः परम अद्वैत विज्ञानं ददाति, आत्मज्ञानम् उपदिशति, तदेव मोक्षकारणं भवति। मोक्ष हेतुः आत्मज्ञान उपदेशः। यः ददाति सः एव यथार्थ गुरुः। अतः उक्तं कृपया। कथं ददाति? अपरा विद्यायाः गुरुः अपरा विद्यां ददाति धनं स्वीकृत्य अथवा किमपि वस्तु स्वीकृत्य अपरा विद्यां ददाति। किन्तु अत्र गुरुः, यथार्थ गुरुः कृपया दयया, अतः एव दया बन्धः इति। कृपया परमदयालुः गुरुः। अतः कृपया परम अद्वैतज्ञानं साधनचतुष्टय सम्पन्नाय शिष्याय ददाति। परम अद्वैत विज्ञानम् इत्युक्ते ब्रह्मणः ज्ञानम्। उत्कृष्ट वेदरहितं ब्रह्म, तस्य ब्रह्मणः ज्ञानं ब्रह्मज्ञानम्। परमं च तत् अद्वैतं च। अद्वैतम् एव परमम्। अद्वैतस्यापि
परमविषयः नास्ति, ब्रह्म एव परमं विषयं, ब्रह्म एव अस्ति, ब्रह्म अद्वैतं, द्वैतब्रह्म नास्ति, अद्वैतं तस्य विज्ञानम्, अतः परमाद्वैत विज्ञानम्, परमं च तत् अद्वैतं परमाद्वैतं तस्य विज्ञानम्। अद्वैत विज्ञानं नाम जीवब्रह्मणोः अभेदः, जीवब्रह्मणोः यः भेदः दृश्यते, लोके व्यवहारे दृश्यते भेदः, सः भेदः भ्रान्तिः पञ्चदशमपि अस्माभिः दृष्टं, भ्रान्त्यात् भेदः कल्पितः, भ्रान्तिः एव अविद्या, सा अविद्या विद्यया एव नश्यति। अतः जीवब्रह्मणोः यः भेदः कल्पितः तस्य समाप्तिः विद्यया एव भवति, अद्वैतविज्ञानेन एव भवति, अतः परमम् इति, परम अद्वैतविज्ञानम्। एतादृशं सूक्ष्म ज्ञानं न केवलं बुद्ध्या लभ्यते इति, अतः कृपया, गुरोः कृपा अनिवार्या, आत्मकृपा यद्यपि आत्मकृपा, ईश्वरकृपा, शास्त्रकृपा, एताः कृपाः आवश्यकाः, तथापि गुरुकृपां विना आत्मसिद्धिः, आत्मज्ञानं न लभ्यते, अतः गुरोः कृपा अनिवार्या वर्तते, कृपया इति उक्तम्। सः गुरुः साक्षात् शिवः एव, गुरुः साक्षात् ब्रह्म, शास्त्रेषु उक्तम् एव। शिवः इति उक्ते अत्र न तु शिवः इति शब्दस्य देवता विशेषवाचकः नास्ति, सः अत्र शिवः इत्युक्ते कल्याणस्वरूपः, ऑस्पीशियस् शिवः, ब्रह्मणः वाचकः शिवः। परमात्मा निराकारः, अतः सः परमात्मा कथम् उपदेशं दातुं शक्नोति, न शक्नोति, अतः एव सः परमात्मा गुरुविग्रहं, गुरुशरीरं धृत्वा एव शिष्यान् अनुगृह्णाति, सः एव अत्र उक्तं कृपा इति, कृपया शिष्याणां कृते अनुग्रहं करोति ईश्वरः, अतः कृपया वै निश्चयेन ददाति। या विद्या गुरुः ददाति सा विद्या न तु कल्पना, न तु कपोल कल्पना, या विद्या शास्त्रेषु प्रतिपादिता सा एव, औपनिषदं ब्रह्म एव गुरुना प्रतिपादितम्, अतः शास्त्र प्रमाणम् इत्यादि वचनशतेभ्यः उपनिषत्सु, पुराणेषु, आगमग्रन्थेषु च शतशः वचनानि सन्ति, यानि समर्थयन्ति यत् गुरुः ईश्वरः च न भिन्नौ स्तः इत्यादि वचनशतेभ्यः ज्ञानोपदेष्टा गुरुः साक्षात् परमेश्वरः एव, तयोः भेदः नास्ति। यस्य देवे पराभक्तिः यथा देवे तथा गुरु इति श्वेताश्वतर उपनिषदि अपि उक्तम्। यथा
यथा देवे शिष्याणां जनानां भक्तिः अस्ति, पराभक्ति, तथा एव गुरौ अपि भवतु। किमर्थं? गुरुः साक्षात् परमेश्वरः एव इति वचनशतेभ्यः, वचनानां शतानि, तेभ्यः वचनशतेभ्यः वचनशतेभ्यः ज्ञानोपदेष्टा गुरुः इति उक्तम्। ज्ञानोपदेष्टा परमेश्वरः, ज्ञानस्य उपदेष्टा, ज्ञानस्य बोधयिता परमेश्वरः, परमात्मा, परमश्च असौ ईश्वरः परमेश्वरः, सः परमेश्वरः। सः यः अस्माकं अस्मान् कृते अस्मान् अज्ञानात् प्रकाशं प्रति नयति। कथं? ज्ञानद्वारा, ज्ञानोपदेशेन। सः कथं साधारणः मनुष्यः भवितुमर्हति न, अतः एव उक्तं सः साक्षात् परमेश्वरः एव। सः एव गुरुवेशेन अस्माकं सम्मुखे तिष्ठति, करुणामूर्तिः। यः पुरुषः करुणया कृपया अद्वैतज्ञानं ददाति प्रदाति, सः साक्षात् शिवः। एतद्विषयम् एतदेव लघुषु शास्त्रेषु भगवान् प्रतिपादितम् अस्ति। अतः अत्र लेशमात्रमपि संशयः न कर्तव्यः, न संशयः, असंशयम्, सन्देहः नास्ति। अथवा श्रीमती सच्चिदानन्दात्मिका गुर्वी अति महत्तरा मूर्तिः। अथवा अथवा इत्युक्ते पक्षान्तरे श्रीमती शोभायुक्ता, ऐश्वर्ययुक्ता श्रीमती सच्चिदानन्दात्मिका, सच्चित् आनंद स्वरूपा गुर्वी। गुर्वी इत्युक्ते महान् इत्यर्थः, अतिमहत्तरा, अत्यन्तं श्रेष्ठा मूर्तिः। मूर्तिः इति पदं स्त्रीलिंग पदं, स्त्रीलिंग शब्दः। अतः एव श्रीमती सच्चिदानन्दात्मिका गुर्वी, ये सर्वे शब्दाः स्त्रीलिंगे वर्तन्ते। गुरुमूर्तिः तस्मै, तस्मै इति सर्वनाम शब्दः प्रसिद्धाय, यः प्रसिद्धः सः तस्मै गुरुमूर्तये, गुरुस्वरूपिणे परमात्मने, सः तस्मै श्रिया अनादि अचिन्त्य माया शक्तिया, अचिन्त्य माया शक्तिया इत्युक्ते अनादि अनाद्यचिन्त्य माया शक्तिया। न अनादिः इत्युक्ते न आदिः यस्याः, सा अनादिः। चिन्तयितुं न शक्या अचिन्त्या, अनादिः च सा अचिन्त्या च सा मायाशक्तिः, मायाशक्तिः। अतः उक्तम् अनाद्यचिन्त्य मायाशक्त्या दक्षिणः, सः दक्षिणः भवति। सः दक्षिणः सृष्टिस्थित्यन्त विरचना निपुणः। सृष्टिः च स्थितिः च अन्तः च सृष्टिस्थित्यन्ताः, सृष्टिस्थित्यन्तानां विरचना, तस्यां यः निपुणः सः दक्षिणः, सः मायाशक्त्या दक्षिणः भवति। यद्यपि परमात्मा निराकारः श्रुतिप्रमाणेन अपि उक्तम् अस्तु अलं मननो इति, तथापि सः परमात्मा मायाशक्त्या श्री तथैव उक्तं श्री दक्षिणामूर्ति श्रिया मायया मायाशक्त्या, सा शक्ति अनादि अचिन्त्य, अनादि शक्ति अचिन्त्य
शक्ति तया मायाशक्त्या जगतः सृष्टिस्थिति प्रलयेषु समर्थः भवति दक्षिणः। दक्षिणः इत्युक्ते समर्थः, सः एव दक्षिणामूर्तिः। श्री इति पदस्य अर्थः श्रिया युक्तः। श्रिया इत्युक्ते मायाशक्त्या, मायया सः दक्षिणः भवति, समर्थः। मायया एव सः तस्य जगत् सृष्टेः श्रुतेः तथा प्रलयश्च निपुणत्वम् आगच्छति। अतः उक्तं श्रिया मायाशक्त्या। तथा सृष्टिस्थित्यन्त विरचना निपुणः च असौ परमार्थतः अमूर्तिः। परमार्थतः अमूर्तिः एव। यद्यपि सः दृश्यते किन्तु सः अमूर्तिः परमार्थतः। व्यावहारिकदृष्ट्या तस्य मूर्तिः, तस्य विग्रहः, तस्य रूपम् अस्ति सगुण ब्रह्म मायाशक्त्या, किन्तु परमार्थतः सः अमूर्तिः आकार विशेषरहितः। आकाशविशेषरहितः आकार विशेषरहितः, आकारस्य विशेषः तेन रहितः, आकार विशेष रहितः इत्युक्ते निराकारः। निराकारः सः परमात्मा, सः दक्षिणः, समर्थः, निपुणः, अनादि चिन्त्या मायाशक्त्या दक्षिणः भवति। सः अत्यन्तं श्रेष्ठा महत्तरा मूर्तिः। नमः इति नमः इत्यादि नमः, सः दक्षिणामूर्तिः, तस्मै इदं नमः। नमः इति शब्दस्य न इत्युक्ते न तु केवलं कायिकप्रणामः, किन्तु अहम् इति यः भावः अस्ति, अहम् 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 इति अहं भावस्य परमात्मनि विलीनीकरणमेव नमस्कारः, एकत्वेन समर्पणम्। अतः उक्तं पृथ्वीभावः। पृथ्वीभावः अस्तु। पृथ्वीभावः, पृथ्वीभावः एव नमस्कारः। विनयेन, विनयः कदा भवति? यदा ज्ञानं भवति यत् सर्वं ब्रह्म इति, तत्र अहङ्कारस्य नाशः भवति। अहं ब्रह्म एव। शरीरेषु तादात्म्य बुद्धेः नाशः भवति। अहं ब्रह्मणः न भिन्नः इति ज्ञानेन पृथ्वीभावः एकत्वं सम्भवति। एकत्वेन समर्पणं, नमस्कारः नमति। तदेव नमस्कारः, वास्तविकनमस्कारः, तदेव वास्तविकनमस्कारः। अतः पृथ्वीभावश्च स्वात्मनः परमेश्वरे एकत्वेन समर्पणं। पृथ्वीभावस्य अर्थः कः इति टीकाकरणेपि उक्तं। पृथ्वीभावः इत्युक्ते स्वात्मनः परमेश्वरे एकत्वेन, अहं जीवः परमात्मनः न भिन्नः, परमात्मनः न भिन्नः इति एकत्वम्, एकत्वज्ञानम्, एकत्वज्ञानेन समर्पणं। या बुद्धिः वर्तते सः पृथ्वीभावः, तया नमः, तस्मै दक्षिणामूर्तये नमः इति। अत्र टीकाकारेण विशेषतया उक्तमस्ति यत् पूर्वार्धः उत्तरार्धः अस्मिन् स्तोत्रे पूर्वार्धेन त्वम्पदमुक्तः। स्तोत्रस्य पूर्वभागे आत्मा इति उक्तमस्ति। आत्मा इति कथनेन जीवात्मनः निर्दिष्टः भवति। त्वं पदार्थः
महावाक्ये तत् त्वम् असि इति महावाक्ये त्रीणि पदानि सन्ति। तत् त्वम् असि इति महावाक्यम्। जीव ब्रह्म ऐक्य वाक्यम् अखंड ब्रह्म बोधक वाक्यम् महावाक्यम्। महावाक्यस्य अर्थः अस्मिन् स्तोत्रे निहितः अस्ति। कथं? टीकाकारेण अत्र उक्तं पूर्वभागे, स्तोत्रस्य पूर्वभागे आत्मा इति उक्तं किल, तेन जीवात्मनः निर्दिष्टः भवति। उत्तरार्धे उत्तरभागे, स्तोत्रस्य उत्तरभागे श्रीगुरुमूर्तये श्री दक्षिणामूर्तये इति पदद्वयेन मूर्तिद्वययुक्तः तत्पदार्थः उक्तः। गुरुमूर्तये पदेन ईश्वरस्य इत्युक्ते तत्पदार्थस्य निर्दिष्टः भवति। कः वाक्ये तत् पदस्य कः अर्थः? ईश्वरः। त्वम् इत्युक्ते जीवः। त्वं जीवः, तत् ब्रह्म पर ईश्वरः। अतः उत्तरार्धे तत्पदार्थः उक्तः, पूर्वार्धे त्वं पदार्थ उक्तः। अतः तयोः समानाधिकरण्यम्। स्वात्मानम् अद्वयमिति, स्वात्मानम् अद्वयमिति सामानाधिकरण्येन यत् तत् शब्दाभ्यां च प्रत्यक् ब्रह्मैक लक्षणः वाक्यार्थः उक्तः। वाक्यार्थः कः इति पृच्छेत्, यदा तयोः सामानाधिकरण्यं यः गुरुः सः एव आत्मा। गुरुः इत्युक्ते ईश्वरः, आत्मा जीवः। अतः यः गुरुः सः एव आत्मा भवति। तस्मै श्री गुरुमूर्तये इति उक्तं किल। तस्मै जीवात्मने, जीवात्मा परमात्मा एव। अतः परमेश्वराय ईश्वराय नमः इति उक्तम्। तेन जीव ब्रह्म ऐक्य, प्रत्यक् ब्रह्म ऐक्य लक्षणः वाक्यार्थः तेन उक्तः। इत्युक्ते अद्वैत सिद्धिः। स्वात्मानम् अद्वयम्, आत्मा स्वात्मा अद्वयम्, द्वय भेदरहितम् अद्वयम्, एकमेव अद्वैतम्। इत्युक्ते पूर्वार्धे त्वं पदार्थः उक्तः, उत्तरार्धे तत्पदार्थः उक्तः। अद्वय आत्मा इति उक्तद्वारा पदद्वयस्य सामानाधिकरण्यं भवति। यः यत् तत् शब्दाभ्यां यः सः, यः परमात्मा, यः जीवः सः एव परमात्मा। यत्तत् सम्बन्धः, यः साक्षात् कुरुते, यः अस्ति, तस्मै इति तत्पदम् अस्ति। सः तत्शब्दस्य चतुर्थी एकवचनं तस्मै, सः तौते। यः सः यत्तत् सम्बन्धः, तदेव उक्तं यत्तत् शब्दाभ्यां, यत् तत् शब्दाभ्यां, यः शब्देन जीवः उक्तः आत्मा, जीवः उक्तः आत्मा, सः शब्देन परमात्मा। अतः यः सः, यः साक्षात् कुरुते प्रबोध समये स्वात्मानम् अद्वयम्, सः तस्मै नमस्कारः इति उक्तद्वारा जीव ब्रह्म ऐक्य लक्षणः उक्तः। असि पदार्थः उक्तः। तत्त्वमसि इति महावाक्ये तत् ईश्वरः, त्वं जीवः असि ऐक्य बोधकं पदम्। अतः जीव ब्रह्म प्रत्यक् ब्रह्मैक्य लक्षणः वाक्यार्थः उक्तः। इत्युक्ते अद्वैत तत्त्वं प्रतिष्ठितं भवति श्लोके। अतः उक्तं सकल वेदांत प्रसिद्धः अयम् एव अर्थः। सकल समस्त वेदांत उपनिषदां प्रसिद्धः अर्थः।
यः जीवब्रह्म ऐक्यमेव प्रसिद्धः रतः तात्पर्यः सः एव उत्तरश्लोकैः इत्युक्ते द्वितीयश्लोकतः आरभ्य अन्तिमश्लोकपर्यन्तं प्रपञ्च्यते तदेव उक्तः इति। अन्ते टीकाकारेण श्लोकस्य अन्वयः अपि दत्तः अस्ति। दर्पणदृश्यमाननगरी तुल्यम् तत्तु निजान्तर्गतं, निज इत्युक्ते आत्मा, आत्मान्तर्गतम्, आत्मनि एव, आत्मनि स्वात्मनि एव अन्तर्गतं भवति इत्युक्ते आत्मनः न बहिः इत्युक्ते आत्मा एव अस्ति। यत् विश्वं दृश्यते तत् आत्मनः बहिः नास्ति इत्युक्ते मिथ्या। उदाहरणं दृष्टान्तः अपि उक्तं, यथा निद्रा स्वात्मनि, निद्रावस्थायां भाग्ये किमपि नास्ति, भाग्ये प्रपञ्चः नास्ति, स्वात्मनि एव दृश्यते। तथा मायया तत्त्वमायाशक्त्या यथा बहिः उद्भूतमिव दृश्यते, यः सः पश्यति, यः प्रबोधसमये अद्वयम् आत्मानं स्वात्मानं साक्षात्कुरुते, प्रबोधसमये ज्ञानसमये ज्ञानकाले सः एव गुरुः दक्षिणामूर्तिः, तस्मै इदं नमः इति अन्वयः। एवमेव अस्य अर्थः वार्तिककारेण। वार्तिककारः कः? सुरेश्वराचार्यः। वार्तिककारः अद्वैत संप्रदाये वार्तिककारः सुरेश्वराचार्यः। तेन एव उक्तः, संगृह्य उक्तः, संक्षेपेण उक्तः, ईश्वरः गुरुः आत्मा इति मूर्ति दृष्ट्या भेदः अस्ति। मूर्ति भेद विभागिने एकः एव आत्मा, सः आत्मा एव ईश्वरः गुरुः आत्मा जीवात्मा इति भिन्नाः दृश्यन्ते, किन्तु एकः एव ब्रह्म एव, एकं ब्रह्म अद्वैत ब्रह्म एव अस्ति। व्योमवत् तस्य सः सर्वव्यापी। व्योमवत् यथा व्योमः, यथा व्योम आकाशः सर्वव्यापी, व्योमवत् तस्य देहः, ईश्वरस्य देहः सः तस्य देहः कुत्र नास्ति। व्योम यथा आकाशः सर्वत्र अस्ति, व्योमवत् व्याप्तः देहः तस्य, इत्युक्ते सः सर्वव्यापी, तस्मै दक्षिणामूर्तेः नमस्कारः इति। यस्य देहः व्योमवत् सर्वत्र भवति, सर्वव्यापी, तस्मिन् भेदः कथं भवति? ईश्वरः गुरुः आत्मा इति भेदः कल्पितभेदः। मूर्तिः नामरूपं, यत् नामरूपं दृश्यते, नामरूपद्वारा भेदः तु कल्पितः एव, तत् वास्तविकतया भेदः अस्ति। अतः गुरुः ईश्वरः आत्मा इति एते भेदाः ब्रह्मणि एव कल्पितभेदाः। तद्ब्रह्म एव गुरुः भवति, आत्मा भवति, ईश्वरः भवति। तद्ब्रह्म सर्वव्यापी, तस्मै ब्रह्मणे दक्षिणामूर्तये नमस्कारः इति प्रथमश्लोकस्य समाप्तिः भवति। द्वितीयश्लोकः अस्ति, बीजस्यान्तरिवाङ्कुरो। बीजस्यान्तरिवाङ्कुरो जगदिदं प्राङ्निर्विकल्पं पुनः। बीजस्यान्तरिवाङ्कुरो जगदिदं प्राङ्निर्विकल्पं पुनः। माया कल्पितदेशकालकलना वैचित्र्यचित्रीकृतम्। कल्पितदेशकालकलना वैचित्र्यचित्रीकृतम्।
मायावीव विजृम्भयत्यपि महायोगी वयस्वेच्छया मायावीव विजृम्भयत्यपि महायोगी योगी स्वेच्छया गच्छया तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये श्रीगुरुमूर्तये नमः नम इदं इदं श्रीदक्षिणामूर्तये श्रीदक्षिणामूर्तये यस्यैव स्फुरणं सदात्मकमसत्कल्पार्थकं भासते यस्यैव यस्यैव स्फुरणं सदात्मकमसत्कल्पार्थकं भासते भासते साक्षात्त्वमसीति वेदवचसा यो बोधयत्याश्रितान् साक्षात् तत्त्वमसीति तत्त्वमसीति वेदवचसा वेदवचसा यो बोधयत्याश्रितान् बोधयत्याश्रितान् यत्साक्षात्करणाद् भवेन पुनरावृत्तिर्भवाम्भोनिधौ यत्साक्षात्करणात् भवेन्न तेन पुनरावृत्ति पुनरावृत्तिर्भवाम्भोनिधौ भवाम्भोनिधौ तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये तस्मै तस्मै श्रीगुरुमूर्तये श्रीगुरुमूर्तये नमः नम इदं इदं दक्षिणामूर्तये श्रीदक्षिणामूर्तये नानाच्छिद्रघटोदरस्थितमहादीपप्रभाभास्वरम् नानाचिद्रकथाधरस्थित नानाचिद्रघटोदरस्थितमहादीपप्रभाभास्वरम् दीपप्रभाभास्वरम् ज्ञानं यस्य तु चक्षुरादिकरणद्वारा बहिस्पन्दते ज्ञानं ज्ञानं यस्य तु यस्य तु चक्षुरादिकरणाद्वारा चक्षुरादिकरणद्वारा बहिस्पन्दते बहिस्पन्दते जानामीति तमेव भान्तमनुभाति तत्समस्तं जगत् ज्ञानामीति ज्ञानामीति तमेव तमेव भान्तमनुभात्येतत्समस्तं भान्तमनुभात्येतत्समस्तं जगत् जगत् तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये तस्मै तस्मै श्रीगुरुमूर्तये नमः श्रीगुरुमूर्तये इदं नम इदं दक्षिणामूर्तये श्रीदक्षिणामूर्तये देहं प्राणमपेन्द्रियाण्यपि चलां बुद्धिं च शून्यं विदुः देहं देहं प्राणमपीन्द्रियाण्यपि प्राणमपीन्द्रियाण्यपि चलां चलां बुद्धिं च बुद्धिं च शून्यं शून्यं विदुः विदुः स्त्रीबालान्ध्यजडोपमा स्वपमिति भ्रान्ता भृशं वादिनः श्रीबालान्धजडोपमा श्रीबालान्धजडोपमा स्वहमिते इति भ्रान्ता भ्रान्ता भृशमवादिनः भृशमवादिनः मायाशक्तिविलासकल्पितमहाव्यामोहसंहारिणे मायाशक्तिविलासकल्पितमहाव्यामोहसंहारिणे तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये श्रीगुरुमूर्तये नमः नम इदं इदं श्रीदक्षिणामूर्तये श्रीदक्षिणामूर्तये रागग्रस्तदिवाकरेन्दुसदृशो भाग्यसमाच्छादनात् राहुग्रस्तदिवाकरेन्दु सदृशो राहुग्रस्तदिवाकरेन्दुसदृशो मायासमाच्छादनात् मायासमाच्छादनात् सन्मात्रक्षरणोपसंहरणतो यो भूत् सुषुप्तः पुमान् सन्मात्रकरणोपसंहरणतो सन्मात्रकरणोपसंहरणतो यो भूत् भूत् सुषुप्तः पुमान् पुमान् प्रागस्वाप्समिति प्रबोधसमये यः प्रत्यभिज्ञायते
रागस्वाप्तमिति इति प्रबोधसमये यः यः प्रत्यभिज्ञायते प्रत्यभिज्ञायते तस्मै श्रीगुरुमूर्तये नमः इदम् श्रीदक्षिणामूर्तये तस्मै तस्मै श्रीगुरुमूर्तये श्रीगुरुमूर्तये नमः नम इदं इदं श्रीदक्षिणामूर्तये श्रीदक्षिणामूर्तये बाल्यादिष्वपि जाग्रदादिषु तथा सर्वास्ववस्थास्वपि बाल्यादिष्वपि बाल्यादिष्वपि जाग्रदादिषु तथा तथा जाग्रदादिषु सर्वावस्थास्वपि सर्वास्वपि व्यावृत्ता स्वनुवर्तमानमहमित्यन्तः स्फुरन्तं सदा व्यावृत्ता व्यावृत्ता स्वनुवर्तमानमहमित्यन्तः स्वनुवर्तमानमहमित्यन्तः स्फुरन्तं स्पष्टं सदा सदा स्वात्मानं प्रकटीकरोति भजतां यो मुद्रया भद्रया स्वात्मानं स्वात्मानं प्रकटीकरोति प्रकटीकरोति भजतां भजतां यो यो मुद्रया मुद्रया भद्रया भद्रया तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये तस्मै तस्मै श्रीगुरुमूर्तये श्रीगुरुमूर्तये नम नम इदं इदं श्रीदक्षिणामूर्तये श्रीदक्षिणामूर्तये विश्वं पश्यति कार्यकारणतया स्वस्वामि सम्बन्धतः विश्वं विश्वं पश्यति पश्यति कार्यकारणतया कार्यकारणतया स्वस्वामि स्वस्वामि सम्बन्धतः सम्बन्धः शिष्याचार्यतया तथैव पितृपुत्राध्यात्मना भेदतः शिष्याचार्यतया शिष्याचार्यतया तथैव तथैव पितृपुत्राध्यात्मना पितृपुत्राध्यात्मना भेदतः भेदतः स्वप्ने जागृति वा य एष पुरुषो माया परिभ्रामितः स्वप्ने स्वप्ने जाग्रति वा जाग्रति य वा य एष एष पुरुषो पुरुषो माया माया परिभ्रामितः परिभ्रामितः तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये तस्मै तस्मै श्रीगुरुमूर्तये नम श्रीगुरुमूर्तये नम इदं इदं श्रीदक्षिणामूर्तये श्रीदक्षिणामूर्तये भूरम्भांस्य नलो निलोऽम्बरमगर्नाथो हिमांशुः पुमान् भूरम्भास्य नलो नीलो भरमहनाथो भूरम्भास्यनलोनिलोऽम्बरमहनाथो हिमांशुः हिमांशुः पुमान् पुमान् इत्याभाति चराचरात्मकमिदं यस्यैव मूर्त्यष्टकम् इत्याभाति इत्याभाति चराचरात्मकमिदं चराचरात्मकमिदं यस्यैव यस्यैव मूर्त्यष्टकम् मूर्त्यष्टकम् नान्यत्किञ्चन विद्यते विमृशतां यस्मात् परस्माद्विभोः नान्यत्किञ्चन नान्यत्किञ्चन विद्यते विद्यते विमृशतां विमृशतां यस्मात् यस्तात् परमात् परस्मात् विभो विभोः विभोः तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये तस्मै तस्मै श्रीगुरुमूर्तये श्रीगुरुमूर्तये नम नम इदं इदं श्रीदक्षिणामूर्तये श्रीदक्षिणामूर्तये सर्वात्मत्वमिति स्फुटीकृतमिदं यस्मादमुष्मिन् स्थवे सर्वात्मत्वमिति सर्वात्मत्वमिति स्फुटीकृतमिदं स्फुटीकृतमिदं यस्मात् यस्मादमुष्मिन् स्थवे मुष्टिस्तवे तेनास्य श्रवणात् तदर्थमननात् ध्यानाच्च सङ्कीर्तनात् वेदास्य तेनास्य श्रवणात् श्रवणात् तदर्थमननात् तदर्थमननात् ध्यानाच्च ध्यानाच्च सङ्कीर्तनात् सङ्कीर्तनात् सर्वात्मत्वमहाभिभूतिसहितं शारीश्वरत्वं स्वतः
सर्वात्मत्वमहाविभूषितस्थितिसहितं स्यादीश्वरत्वं स्वतः स्यादीश्वरत्वं स्वतः सिद्धे तत्पुनरष्टधा परिणतं चैश्वर्यमव्याहतम् छिद्येत तत्पुनरष्टधा तत्पुनराष्टद्या परिणतं परिणतं वैश्वर्यमव्याहतम् ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्तिः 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 हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ धन्यवादः धन्यवादः जी। धन्यवादः जी। धन्यवाद जी।